अथ पञ्चत्रिंशोऽध्यायः हिमालय उवाच योगं वद महेशानि साङ्गं संवित् प्रदायकं कृतेन येन योग्योऽहं भवेयं तत्त्वदर्शने। देवी उवाच न योगो न वसपृष्ठे न भूमौ न रसातले ऐक्यं जीवात्मनोराहुर्योगं योगविशारदाः तत्प्रत्यूहा षडाख्याता योगविघ्नकरानघ कामक्रोधौ लोभमोहौ मदमात्सर्यसंज्ञकौ योगाङ्गैरेव भित्वा नान्योगिनो योगमाप्नुयुः यमं नियममासन प्राणायामौ ततः परं प्रत्याहारं धारणाख्यं ध्यानं सार्धं समाधिना अष्टाङ्गान्याहुरेतानि योगिनां योगसाधने अहिंसा सत्यमस्तेयं ब्रह्मचर्यं दयार्जवं क्षमाधृतेर्मिताहारः शौचं चेति यमादश तपःसन्तोष आस्तिक्यं दानं देवस्य पूजनं सिद्धान्तश्रवणं चैव ह्रीर्मतिश्च जपोहुतं दशैते नियमा प्रोक्ता मया पर्वतनायक पद्मासनं स्वस्तिकं च भद्रं वज्रासनं तथा वीरासनमिति प्रोक्तं क्रमादासनपञ्चकम् ऊर्वोरुपरि विन्यस्य सम्यक् पादतले शुभे अङ्गुष्ठौ च निबध्नीयादस्ताभ्यां व्युत्क्रमात्तमः पद्मासनमिति प्रोक्तं योगिनां हृदयङ्गमं जानुर्वोरन्तरे सम्यक् कृत्वा पादतले शुभे ऋजुकायो विषेद्योगी स्वस्तिकं तत्प्रचक्षते सीवन्या पार्श्वयोर्न्यस्य गुल्फयुग्मं सुनिश्चितं वृषनाधपादपार्ष्णे पार्ष्णिभ्यां परिबन्धयेत् भद्रासनमिति प्रोक्तं योगिभिः परिपूजितम् ऊर्वोपादौ क्रमाण्यस्य जान्वो प्रत्यङ्मुखाङ्गुली करो विदध्या दाख्यातं वज्रासनमनुत्तमम् एकं पादमदकृत्वा विन्यस्योरुं तथोत्तरे ऋजुकायो विषेद्योगी वीरासनमितीरितम् इडयाकर्षयेद्वायुं बाह्यं षोडशमात्रया धारयेत् पूरितं योगी चतुष्षष्ट्या तु मात्रया सुषुम्नामध्यगं सम्यग् द्वात्रिंशन्मात्रया शनैः नाड्या पिङ्गलया चैव रेचयेद्योगवित्तमः प्राणायाममिमं प्राहुर्योगशास्त्रविशारदाः भूयो भूयः क्रमात् तस्य
बाहुख्यमेवं समाचरेत् मात्रा वृद्धिक्रमेणैव सम्यक् द्वादश षोडश जपध्यानादिभिः सार्धं सगर्भं तं विदुर्बुधाः तदपेतं विगर्भं च प्राणायामं परे विदुः क्रमादभ्यस्यत पुंसो देहे स्वेदोद्गमोधमः मध्यमकम्पसंयुक्तो भूमित्यागः परो मतः उत्तमस्य गुणावाप्तेर्यावच्छील नमिष्यते इन्द्रियाणां विचरतां विषयेषु निरर्गलं बलादाहरणं तेभ्यः प्रत्याहारोऽभिधीयते अङ्गुष्ठगुल्फजानूरु मूलाधोलिङ्गनाभिषु हृद्ग्रीवाकण्ठदेशेषु लम्बिकायां ततो नसि भ्रोमध्ये मस्तके मूर्ध्नि द्वादशान्ते यथाविधि धारणं प्राणमरुतो धारणेति विन निगद्यते समाहितेन मनसा चैतन्यान्तरवर्तिनाम् आत्मन्यभीष्टदेवानां ध्यानं ध्यानमिहोच्यते समत्वभावना नित्यं जीवात्मपरमात्मनो समाधिमाहुर्मुनयः प्रोक्तमष्टाङ्गलक्षणं इदानीं कथयेतेऽहं मन्त्रयोगमुत्तमम् विश्वं शरीरमित्युक्तं पञ्चभूतात्मकं नग चन्द्रसूर्याग्नितेजोभिर्जीवब्रह्मैक्यरूपकं तिस्रकोट्यस्तदर्धेन शरीरे नाड्यो मताः तासु मुख्या दश प्रोक्ताभ्यस्तिस्रो व्यवस्थिताः प्रधानामेरुदण्डेऽत्र चन्द्रसूर्याग्निरूपिणी इडवामे स्थिता नाडी शुभ्रातु चन्द्ररूपिणी शक्तिरूपातु सा नाडी साक्षादमृतविग्रहा दक्षिणेया पिङ्गलाख्या पुंरूपा सूर्यविग्रहा सर्वतेजोमयी सा तु सुषुम्ना वह्निरूपिणी